चतुर्थस्कन्धः अथाष्टमोऽध्यायः 8th chapter। मैत्रेय उवाच सनकाद्या नारदश्च रिपुर्हंसोरुणिर्यतिः नैते गृहान् ब्रह्मसुता यावसन् ऊर्ध्वरेतसः वृषाधर्मस्य भार्यासीत् दम्भं मायां च शत्रुघ्न असूतमिथुनं तत्तु निर्रतिर्जगृहेः प्रजः तयो समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिः स्वसाकलिः दुरुक्तो कलिराधत्त भयं मृत्युं च सत्तम तयोश्च मिथुनं जज्ञे यातनानिरयस्तथा संग्रहेण मया ख्यातः प्रतिसर्गस्तवानघ त्रिश्रुत्वैतत्पुमान् पुण्यं विदुनोत्यात्मनोमलम् अथात कीर्तये वंशं पुण्यकीर्ते कुरुद्वः स्वायम्भुवस्यापि मनोः हरेरंशांशजन्मनः प्रियव्रतोत्तानपादो शतरूपापते सुतो वासुदेवस्य कलया रक्षायां जगतस्थितो जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः सुरुचिः प्रेयसी पत्युः नेतरायत्सुतो ध्रुवः एकदा सुरुचे पुत्रम् अङ्कमारोप्य लालयन् उत्तमं नारुरुक्षन्तं ध्रुवं राजाभ्यनन्दत तथा चिकीर्षमाणं तं सपत्न्याः तनयं ध्रुवं सुरुचिः शृण्वतो राज्ञः शेषमाहाति गर्विता न वत्सर्पतेर्दिष्ट्यं भवान् आरोढुमर्हति न गृहीतो मया यत्त्वं कुक्षौ अपि नृपात्मजः बालोऽसि बतनात्मानम् अन्यस्त्रीगर्भसंभृतं नूनं वेद भवान् यस्य दुर्लभेऽर्थे मनोरथः तपसाराध्यपुरुषं तस्यैवानुग्रहेण मे गर्भे त्वं साधयात्मानं यदीच्छसि नृपासनं मैत्रेय उवाच मातुः सपत्न्या सदुरुक्तिविद्धः श्वसन् वृषा दण्डहतो यथा हित्वामिषन्तं पितरं सन्नवाचं जगाम मातुः प्ररुदन् सकाशं तं निःश्वसन्तं स्फुरिताधरोष्टं सुनीतिरुत्सङ्ग उदुह्य बालं निशम्य तत्पौरमुखानितान्तं सा विव्यथे यद्गदितं सपत्न्या सोत्सृज्य धैर्यं विललाप शोकदावाग्निनादावलतेव बाला वाक्यं सपत्न्या स्मरति सरोजश्रियादृशा बाष्पकलामुवाह दीर्घं श्वसन्ति वृजिनस्य पारम् अपश्यति बालकमाह बाला मा अमङ्गलं तात परेषु मंस्था भुङ्क्ते जनो यत्परदुःखदस्तत् सत्यं सुरुच्या विहितं भवान् मे यद्दुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वावोढुमिडस्पतिर्माम् आतिष्ठ तत्तात विमत्सरस्त्वम् उक्तं समात्रापि यदव्यलीकम् आराधयादोक्षजत्पादपद्मं यदि च से अध्यासनमुत्तमो यथा यस्याङ्घ्रिपद्मं परिचर्य विश्वविभावनायात्तगुणाभिपत्तेः अतोऽद्य तिष्ठत् खलु पारमेष्ट्यं पदं जितात्मश्वसनाभिवन्द्यं तथा मनुर्वो भगवान् पितामहो यमेकमद्या पुरुदक्षिणैर्बकैः इष्ट्वाभिपेदे दुरवापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यं तमेव वत्साश्रय भृत्यवत्सलं मुमुक्षुभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषं नान्यं ततः पद्मपलाशलोचनात् दुःखच्चिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमानया मैत्रेय उवाच एवं सञ्जल्पितं मातुः आकर्ण्यार्थागमं वचः सन्नियम्यात्मनात्मानं निश्चक्रामपि तु पुरात् नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितं स्पृष्ट्वा मूर्धनीयगग्नेन
पाणिना प्राह विस्मितः अहो ते च क्षत्रियाणां मानभङ्गम् अमृष्यता बालोऽप्ययं हृदा दत्ते यत्समातुः असद्वचः नारद उवाच नाधुनाप्यवमानं ते सम्मानं वापि पुत्रक लक्षयामः कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न हि असन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोके निजकर्मभिः परितुष्येत तस्तात् तावन्मात्रेण पूरुषः दैवोपसादितं यावत् वीक्ष्य ईश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगेनावरुरुत्ससि यत्प्रसादं स वै पुंसां दुराराध्यो मतो मम मुनयः पदवीं यस्य निस्सङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निवर्ततामेष निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैव विहितं स तेन सुखदुःखयोः आत्मानं तोषयन् देहे तमसः पारमृच्छति गुणादिकान्मुदं लिप्सेत् अनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छेत् न तापैरभिभूयते ध्रुव उवाच सोऽयं शमो भगवता सुखदुःखहतात्मना दर्शितकृपया पुंसां दुर्दर्शोऽस्मद्विधैस्तु यः अतापि मे अविनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैः न भिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं जिगीषो साधुवर्त्म मे ब्रूहि अस्मत्पितृभिः ब्रह्मन् अन्यैरपि अनधिष्ठितम् नूनं भवान् भगवतो योऽङ्गजः परमेष्ठिनः पितुदन्हटते वीणां हितार्थं जगतोऽर्कवत् मैत्रेय उवाच इत्युदाहृतमाकर्ण्य भगवान् नारदस्तदा प्रीतः प्रत्याहतं बालं सद्वाक्यम् अनुकम्पया नारद उवाच जनन्याभिहितः पन्था स वै निःश्रेयसस्य ते भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकाममोक्षाख्यं य इच्छेत् श्रेय आत्मनः एकमेव हरेस्तत्र कारणं पादसेवनं तत्तात गच्छ भद्रं ते यमुनायाः तटं शुचि पुण्यं मधुवनं यत्र सानिध्यं नित्यदा हरेः स्नात्वानुसवनं तस्मिन् कालिन्द्यासलिले शिवे कृत्वोचितानि निवसन् आत्मनः कल्पितासनः प्राणायामेन त्रिवृता प्राण इन्द्रियमनोबलं शनैर्बुधस्याभिध्यायेत् मनसा गुरुणा गुरुं प्रसादाभिमुखं शश्वत् प्रसन्नवदने क्षणं सुनासं सुभ्रुवं चारुकपोलं सुरसुन्दरं तरुणं रमणीयाङ्गम् अरुणोष्टे क्षणाधरं प्रणताश्रयनं नृम्णं शरण्यं करुणार्णवं श्रीवत्साङ्गं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदापद्मैः अभिव्यक्तचतुर्भुजं किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं पीतकौशेयवाससं काञ्चीकलापपर्यस्तं लसत्काञ्चननूपुरं दर्शनीयतमं शान्तं मनोनयनवर्धनं पद्भ्यां नकमनिश्रेण्या विलसद्भ्यां समर्चतां हृत्पद्मकर्णिकादिष्ट्यम् आक्रम्यात्मन्यवस्थितं स्मयमानम् अभिध्यायेत् सानुरागावलोकनं नियतेन एकभूतेन
मनसा वरदर्शभम् एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्या परया तूर्णं सम्पन्नं न निवर्तते जप्यश्च परमो गुह्यः श्रूयता मे नृपात्मज यं सप्तरात्रं प्रपठन् पुमान् पश्यति खेचरान् ॐ नमो भगवते वासुदेवाय मन्त्रेण अनेन देवस्य कुर्यात् द्रव्यमयीं बुधः सपर्या विदिदै द्रव्यैः देशकालविभागवित् सलिले शुचिभिर्माल्यैः वन्यैर्मूलफलादिभिः षष्ठाङ्कुरांशुकैश्चार्ते तुलस्या प्रियया प्रभुं लब्ध्वा द्रव्यमयीम् अर्चां चित्यं वादिषु वार्चयेत् आभृतात्मा मुनिशान्तः यतवाङ्मितवन्यभुक् स्वेच्छावतारचरितैः अचिन्त्य निजमायया करिष्यति उत्तमश्लोकः तद्ध्यायेद् हृदयङ्गमम् परिचर्या भगवतो यावत्यः पूर्वसेविताः तामन्तहृदयेनैव प्रयुञ्ज्यान्मन्त्रमूर्तये एवं कायेन मनसा वचसा च मनोगतं परिचर्यमानो भगवान् भक्तिमत्परिचर्यया पुंसाम् अमायिनां सम्यग् भजतां भाववर्धनः श्रेयो दिशत्यभिमतं यद्धर्मादिषु देहिनां विरक्तश्च इन्द्रियरथो भक्तियोगेन भूयसा तं निरन्तरभावेन भजेताधा विमुक्तये इत्युक्तः तं परिक्रम्य प्रणम्य च नृपार्भकः ययो मधुवनं पुण्यं हरेः चरणचर्चितं तपोवनं गते तस्मिन् प्रविष्टोऽन्तः पुरं मुनिः अर्हितार्हणको राज्ञा सुखासीन उवाच तं नारद उवाच राजन् किं ध्यायसे दीर्घं मुखेन परिशुष्यता किं वा नरिष्यते कामो धर्मो वा अर्थेन संयुतः राजोवाच सुतो मे बालको ब्रह्मण् स्त्रैणेन अकरुणात्मना निर्वासितः 5 वर्षः सह मात्रा महान् कविः अप्यनाथं वने ब्रह्मण् मास्मादन्यर्भकं वृकाः श्रान्तं शयानं क्षुदितं परिम्लानमुखाम्बुजम् अहो मे बत दौरात्यं स्त्रीजितस्य उपधारय योऽङ्कं प्रेम्णारुरुक्षन्तं नाभ्यनन्दम् असत्तमः नारद उवाच मामासु च स्वतनयं देवगुप्तं विशाम्पते तत्प्रभावम् अविज्ञाय प्रावृन्ते यद्यशो जगत् सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभुः ऐष्यति अचिरतो राजन् यशो विपुलयन्तव मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विशुद्ध्य जगदीपतिः राजलक्ष्मीमनादृत्य पुत्रमेव अन्वचिन्तयत् तत्राभिषिक्तः प्रयतः तामुपोष्य विभावरीं समाहितः पर्यचरत् ऋष्यादेशेन पूरुषं त्रिरात्रान्ते कपित्थबदराशनः आत्मवृत्त्यनुसारेण मासं निन्ये अर्चयन्नरिं द्वितीयं च तथा मासं षष्ठे अर्भको दिने तृणपर्णादिभिः शीर्णैः कृतान्नोऽभ्यर्चयद्विभुं तृतीयं चानयन्मासं नवमे हने अभक्ष उत्तमश्लोकम् उपाधावत्समाधिना चतुर्थम् अपि वै मासं द्वादशे हने वायुभक्षो जितश्वासः ध्यायन् देवमधारयत् पञ्चमे मास्यनुःप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थोस्तानुरिवाचलः सर्वतो मन आकृष्य हृदि भूतेन्द्रियाशयं ध्यायन् भगवतो रूपं नाद्राक्षीत् किञ्चनापरम् आधारं महदादीनां प्रधानपुरुषेश्वरं
ब्रह्मधारयमानस्य त्रयो लोकाश्च कम्पिरे यदैकपादेन स पार्थिवार्भकः तस्थौ तदङ्गुष्टनिपीडिता महे न नाम तत्रार्धमिभेन्द्रधिष्ठिता तरीव सव्येतरदः पदे पदे तस्मिन्नभिध्यायति विश्वमात्मनो द्वारं निरुध्यासुमनन्यया धिया लोकानिरिश्वासनिपीडिता वृषं स लोकपाला शरणं ययुर्हरिं देवा ऊचुः नैवं विदामो भगवन् प्राणरोधं चराचरस्य अखिलसत्त्वधाम्नः विदेहि तन्नो वृजिनाद्विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यं श्रीभगवानुवाच मा भैष्टबालं तपसो दुरत्ययात् निवर्तयिष्ये प्रतियातस्वधाम यतो हि वप्राणनिरोध आसीत् औतानपादिः मयि सङ्गतात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवचरिते अष्टमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।